गणेशपुराणं क्रीडाखण्ड द्वितीयोऽध्यायः नरान्तक देवान्तकाभ्यां वरप्राप्तिः। व्यासोवाच अनुष्ठानं कथं ब्राह्मन् कुत्र वातो प्रचक्रतुः तत्सर्वं विस्तराद् ब्रूहि सादरं मम पृच्छतः। ब्रह्मोवाच साधु पृष्टं त्वया व्यास सर्वं ते कथयेऽधुना चक्रतुस्तावनुष्ठानं देवान्तक नरान्तको पितरौ राज्ञां गृहीत्वैव जग्मतुर्गहनं वनं गत्वारो यत्र वायोर्नाद्रुमलताकुलम् वापिकासारसहितं पुष्पपल्लवशोभितं विशालगह्वरगिरी नानाप्रस्तरशाली च तत्र स्थिता तावुभावेतो प्रारभेतां महत्तपः एकाङ्गुष्ठे स्थितौ चौभौ तत्र तौ स्थिरचेतसा जपन्तौ नारदप्रोक्तां विद्यां पञ्चाक्षरीं शुभां ध्यायन्तौ शङ्करं देवं सहस्रपरिवत्सरान् निराहारो वायुभक्षौ शरदां द्विसहस्रकं सहस्रवर्षं पत्राणि पक्वाणि चक्षतुश्चतो एवं दशसहस्राणि वर्षाणि जपतोर्ययुः विवृद्धे भूरि तपसि ततश्च तेजसा तयोः सूर्यो भोन्मन्दकिरणो भस्मोद्धूलितदेहयोः व्याघ्राजिने चक्षमाले बिभ्रतो गजचर्मणि पुपूजतुरुषकाले शम्भुं कुसुमपल्लवैः तस्मिन् तपोवने तात तयोरद्भुततेजसा जातिवैरा सुनिर्वैरा आसन् सिंह गजादयः एवं तत्तपसा तुष्टः पञ्चवक्त्रस्त्रिलोचनः दशबाहुरपर्णाङ्गो व्याघ्रेभचर्मशूलवान् बिभ्रच्चिरसि गङ्गां च डमरुं दक्षिणे करे फणिहारसमायुक्तो रुण्डमालालसद्गलः वृषारूढो नीलकण्ठः प्रभया भासिताम्बरः नानालङ्कारसंयुक्तः श्वेताङ्गश्चन्द्रशेखरः दृष्ट्वा तौ तादृशं देवं हर्षमापत्तुरुत्तमम् ननर्तुतुरुभौ पश्चात् साष्टाङ्गं प्रणिपेततुः बद्धाञ्जले पुटौ तौ तं देवदेवं समूचतुः धन्यौ नौ पितरौ देव जनुषी नयने तपः धन्यं कुलं च देहौ च यतो दृष्टो महेश्वरः वेदान्तगोचरो गम्यो वाचो यस्मादुपावृत्ताः आगमकुण्ठितो यत्र षट्शास्त्राण्यथमानसम् सहस्रवदनस्तोतुं नक्षमसनकादयः न शक्ता सर्वजगतः कर्ता पातापहारकः रङ्कं करोति राजानं रङ्कमेव च
सर्पं करोति वलयं वलयं सर्पमेव च अधनं यो धनाढ्यं च धनाढ्यम् अधनं तत् श्रुत्वैवं स तयोर्वाणीं प्रोवाच च उमापतिः साधु साधु श्रुतं वाक्यामृतं वां समुदमय तपसा परितुष्टो वां वृषारूढा सहो मया आगतो ध्याननिष्ठाभ्यां याचेतां वाञ्छितान् वरान् कवच अन्धकारेरिदं वाक्यं श्रुत्वा तो प्रोचतुस्तदा हर्षगद्गदया वाचा देवान्तक नरान्तका यदि तुष्टोऽसि देवेश सर्वेश जगदीश्वरः यदि त्वया वरादेया यद्यनुग्राहयथा च न तदा देव मनुष्येन्द्र यक्ष रक्ष पिशाचतः मानवोरगन्धर्वाप्सरः किन्नरतोऽपि च सर्वशस्त्रास्त्रतो वान्यग्राम्य पश्वादितोऽपि च ग्रहनक्षत्रभूतेभ्यो दानवासुरतोऽपि च न दिवा न च रात्रौ वा कृमिकीटादितोऽपि वा मृत्युः कदापि नौ स्याच्च प्रसादा जगदीश्वर त्रैलोक्यराज्यं नौ यच्च भक्तिं ते चरणेऽपि च कवच तौ जगाद ततः शूली प्रसन्नस्तपसा तयोः समाकर्ण्य वरान् सर्वान् भक्तयोर्वृषभध्वजः शिववाच यदिष्टं वाञ्छितं सर्वं तत्तथा न तदन्यथा अभयं सर्वतो मृत्यो त्रैलोक्ये राज्यमेव च लप्स्यतो लप्स्यते चापि भवद्भ्यामन्तको भयम् तयो शीर्ष्णोरधाच्छम्भोरभयं करपङ्कजम् एवं प्राप्येप्सि तान् कामान् अन्तर्धानं ययोषवः तावनुज्ञाततो गृह्येत्तस्मिन्नन्तरिते गृहम् ईयतुस्तं परिक्रम्य प्रणम्य च प्रपूज्य च हर्षेण पितरौ दृष्ट्वा निमत्तोर्वृषहर्षितो आलिङ्ग्य पितरौ तौ तो निजवृत्तान्तमोचतुः अग्राय मस्तकं प्राह पिता तौ तनयो मुदा युवयो सुवरप्राप्त्या दर्शनाञ्चङ्करस्य च पावितं जन्मचकुलम् अर्जितं सुमहद्यशः श्रुत्वोदन्तं शीतलानि जातान्यङ्गानि मे सुता जाता चामृतपानस्य परातृप्तिर्न संशयः मात्राव्यक्ता बुभुजतोस्ततोऽन्नं विविधं शुभम् पित्रा समं ब्राह्मणैश्च वेदशास्त्रविशारदैः ततः स पूजयामास नानालङ्कारभूषणैः तौ पुत्रो ब्राह्मणांश्चैव तेभ्यो गृहया शिशो बहु विससर्ज्य प्रणम्यैतान् व्यतीय तुरुभौ निशाम् विससर्ज्य प्रणम्यैतान् व्यतीय तुरुभौ निशाम् इति श्रीमन्महागणेश्वरे महापुराणे क्रीडाखण्डे द्वितीयोऽध्यायः।